तथा भ्रुवति तारे तु ताराधिपति वर्तसि वर्षसि अथ मेने हृतं राज्यं हनुमानङ्गदेन तत् बुद्ध्या हृष्टाङ्गया युक्तं चतुर्बलं समन्वितं चतुर्दशगुणं मेने हनुमान् वालिनः सुतम् आपूर्यमानं शश्वच्च च तेजोबलपराक्रमैः शशिनम् शुक्लपक्षादौ वर्धमानमिव श्रियाम् बृहत्पतिसमं बुद्ध्या विक्रमे सदृशं रिपितुः शुश्रूषमानं ता तारस्य शुक्रस्यैव पर पुरन्दरम् भर्तुरथे परिश्रान्तं सर्वशास्त्रविशारदः अभिसन्धातुमारेभे हनुमानं गदं ततः स चतुर्नामुपायानां द्वितीयमुपवर्णयन् वेदयामास तान् सर्वान् वानरान् वाक्यसम्पदा तेषु सर्वेषु विभिन्नेषु ततो भीषयदङ्गदम् भीषणैर्विविधैर्वाक्यैः कोपोपाय अपायसमन्वितैः त्वं समर्थतरस्पित्रा युद्धे तारेय वै ध्रुवं दृढं धारयितुं शक्तः कपिराज्यं यथा पिता नित्यमस्थितरा रचिता हि कपयो करिपुङ्गव नाज्ञाप्यं विपशि विप विषहि विषहिष्यन्ति पुत्रदारं विना त्वया त्वां नैते ह्यनुरज्जेयुः प्रत्यक्षं प्रवदामिते यतयम जांबवान नीलह सुहोत्रक्ष सुहोत्रस्य महाकपिहि नह्यहं तेयिमे सर्वे मा समादानादि बीर्यगुनैहि दण्डेनत्वया शक्य सुग्रीवादपकर्षितुं विगृह्य आसन सन सनमव्याहुर दुर्बल नलीयसा आत्मरक्षक नीगृह गृह दुर्बल या चेम मे छात्रे मतंग मत बलमिति श्रुतं एतल्लक्ष्मणबाणानाम् ईक्ष ईक्षत्का ईषत्कार्यं विदारयान् विदारणं स्वलं हि कृतमिन्द्रेण क्षिपता ह्यशनिं पुरा लक्ष्मणो निशितैर्बाणैर्बिन्द्यात् पत्रपुटं तत्यता लक्ष्मणस्य च नाराच बहवस्सन्ति वज्राशनि समस्पर्शा गिरीनामपि तारका तारकाः अवस्थानं यदैव यदैव त्वम् आशिष्यसि परन्तप तदैव सर्वे

बन्धुभिः तृणादपि वृषो वृषो विघ्नह अस्पन्दमनाद् भविष्यसि अत्युग्र वेगानिषिता गोरा लक्ष्मणसहायकाः अपावृत्तम जिगांसन्तो महावेगा दुरासदाहा अस्माभिस्तुगतं सार्दं विनितं अवनीतवत्